शनिकाले श्रुति नमामि कृष्णरूपिणीं कृष्णाङ्गयष्टधारिणीं समग्रतत्त्वसागरम् अपारपारगह्वरां शिवाप्रभां समुज्ज्वलां स्फुरच्छशाङ्कशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुर्जितां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वसूचितां मृतास्थिनिर्मितस्रजां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदपारभूषणां भुजङ्गहारहारिणीं कपालखण्डधारिणीं सुधानिकौपकारिणीं सुरेन्द्रवैरिघातिनीं कुठारपाशचापिनीं कृतान्तकामभेदिनीं शुभां कपालमालिनीं सुवर्णकल्पशाखिनीं श्मशानभूमिवासिनीं द्विजेन्द्रमौलिभाविनीं तमोऽन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दलां सुभृङ्गबृन्दमञ्जुलां प्रजायिनीं प्रजावतीं नमामि मातरं सतीं स्वकर्मकारणे गतिं हरप्रियां च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि मां जयन्ति ते स्तुवन्ति ये शुभं लभन्त्यमोक्षतः सदैव ते हतद्विषः परं भवन्ति सज्जुषः चराः परे शिवे धुना प्रसादि मां करोमि किम् अतीव मोहितात्मनो वृथा विचेष्टितस्य मे गुरुं प्रसादितं मनो यथास्मि जन्मभञ्जनः तथा भवन्तु तावका यथैव घोषितालकाम् इमां स्तुतिं ममेरितां पठन्ति काले साधका न ते पुनः सुदुस्तरे पतन्ति मोहगह्वरे नमामि कृष्णरूपिणीं कृष्णाङ्गयष्टधारिणीं समग्रतत्त्वसागरम् अपारपारगह्वरां शिवाप्रभां समुज्ज्वलां स्फुरच्छशाङ्कशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुर्जितां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वसूचितां मृतास्थिनिर्मितस्रजां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदपारभूषणां भुजङ्गहारहारिणीं कपालखण्डधारिणीं सुधानिकौपकारिणीं सुरेन्द्रवैरिघातिनीं कुठारपाशचापिनीं कृतान्तकामभेदिनीं शुभां कपालमालिनीं सुवर्णकल्पशाखिनीं श्मशानभूमिवासिनीं द्विजेन्द्रमौलिभाविनीं तमोऽन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दलां सुभृङ्गबृन्दमञ्जुलां प्रजायिनीं प्रजावतीं नमामि मातरं सतीं स्वकर्मकारणे गतिं हरप्रियां च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि मां जयन्ति ते स्तुवन्ति ये शुभं लभन्त्यमोक्षतः सदैव ते हतद्विषः परं भवन्ति सज्जुषः चराः परे शिवे धुना प्रसादि मां
करोमि किम् अतीव मोहितात्मनो वृथा विचेष्टितस्य मे गुरुं प्रसादितं मनो यथास्मि जन्म भञ्जन तथा भवन्तु तावका यथैव घोषितालकाम् इमां स्तुतिं ममेरितां पठन्ति काले साधका न ते पुनः सुदुस्तरे पतन्ति मोहगह्वरे नमामि कृष्णरूपिणीं कृष्णाङ्गयष्टधारिणीं समग्रतत्त्वसागरम् अपारपारगह्वरां शिवाप्रभां समुज्ज्वलां स्फुरच्छशाङ्कशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुताम् अतर्क्यरुचिरुर्जितां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वसूचितां मृतास्थिनिर्मितस्रजां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदपारभूषणां भुजङ्गहारहारिणीं कपालखण्डधारिणीं सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं कुठारपाशचापिनीं कृतान्तकामभेदिनीं शुभां कपालमालिनीं सुवर्णकल्पशाखिनीं श्मशानभूमिवासिनीं द्विजेन्द्रमौलिभाविनीं तमोऽन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दलां सुभृङ्गबृन्दमञ्जुलां प्रजायिनीं प्रजावतीं नमामि मातरं सतीं स्वकर्मकारणे गतिं हरप्रियां च पार्वतीम् अनन्तशक्तिकान्तिदां यशोर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरि त्रिलोचने प्रसीद देवि पाहि मां जयन्ति ते स्तुवन्ति ये शुभं लभन्त्यमोक्षतः सदैव ते हतद्विषः परं भवन्ति सज्जुषः चरापरे शिवे धुना प्रसादि मां करोमि किम् अतीव मोहितात्मनो वृथा विचेष्टितस्य मे गुरुं प्रसादितं मनो यथास्मि जन्म भञ्जन तथा भवन्तु तावका यथैव घोषितालकाम् इमां स्तुतिं ममेरितां पठन्ति काले साधका न ते पुनः सुदुस्तरे पतन्ति मोहगह्वरे नमामि कृष्णरूपिणीं कृष्णाङ्गयष्टधारिणीं समग्रतत्त्वसागरम् अपारपारगह्वरां शिवाप्रभां समुज्ज्वलां स्फुरच्छशाङ्कशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुताम् अतर्क्यरुचिरुर्जितां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वसूचितां मृतास्थिनिर्मितस्रजां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदपारभूषणां भुजङ्गहारहारिणीं कपालखण्डधारिणीं सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं कुठारपाशचापिनीं कृतान्तकामभेदिनीं शुभां कपालमालिनीं सुवर्णकल्पशाखिनीं श्मशानभूमिवासिनीं द्विजेन्द्रमौलिभाविनीं तमोऽन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दलां सुभृङ्गबृन्दमञ्जुलां प्रजायिनीं प्रजावतीं नमामि मातरं सतीं स्वकर्मकारणे गतिं हरप्रियां च पार्वतीम् अनन्तशक्तिकान्तिदां यशोर्थभुक्तिं
भुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि मां जयन्ति ते स्तुवन्ति ये शुभं लभन्त्यमोक्षतः सदैव ते हतद्विषः परं भवन्ति सज्जुषः चरापरे शिवेधुना प्रसादि मां करोमि किम् अतीव मोहितात्मनो वृथा विचेष्टितस्य मे गुरुं प्रसादितं मनो यथास्मि जन्मभञ्जनः तथा भवन्तु तावका यथैव घोषितालकाम् इमां स्तुतिं ममेरितां पठन्ति काले साधका न ते पुनः सुदुस्तरे पतन्ति मोहगह्वरे नमामि कृष्णरूपिणीं कृष्णाङ्गयष्टधारिणीं समग्रतत्त्वसागरम् अपारपारगह्वरां शिवाप्रभां समुज्ज्वलां स्फुरच्छशाङ्कशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुर्जितां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वसूचितां मृतास्थिनिर्मितस्रजां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदपारभूषणां भुजङ्गहारहारिणीं कपालखण्डधारिणीं सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं कुठारपाशचापिनीं कृतान्तकामभेदिनीं शुभां कपालमालिनीं सुवर्णकल्पशाखिनीं श्मशानभूमिवासिनीं द्विजेन्द्रमौलिभाविनीं तमोऽन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दलां सुभृङ्गभृङ्गमञ्जुलां प्रजायिनीं प्रजावतीं नमामि मातरं सतीं स्वकर्मकारणे गतिं हरप्रियां च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि मां जयन्ति ते स्तुवन्ति ये शुभं लभन्त्यमोक्षतः सदैव ते हतद्विषः परं भवन्ति सज्जुषः चरापरे शिवेधुना प्रसादि मां करोमि किम् अतीव मोहितात्मनो वृथा विचेष्टितस्य मे गुरुं प्रसादितं मनो यथास्मि जन्मभञ्जनः तथा भवन्तु तावका यथैव घोषितालकाम् इमां स्तुतिं ममेरितां पठन्ति काले साधका न ते पुनः सुदुस्तरे पतन्ति मोहगह्वरे इति काली रहस्य ब्रह्मकृत श्रीकाली स्तुतिः।